श्रीशैलपुत्री स्तोत्रम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान। सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमं दुर्गात्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता। प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूला धारस्तुतां प्रथमं दुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदना पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्।